दशकं 6 नारायणम् अखिलगुरु भगवन्नमस्ते सर्वत्र नामसङ्कीर्तनं गोविन्दा गोविन्दा। एवं 14 जगन्मयतां गतस्य पातालमीश तव पादतलं वदन्ति पादोत्वदेशमपि देवरसातलं ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्गे तलातलमथो सुतलं च जानो किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जगनमम्बरमम्बनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु पालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरपि आनैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्दा छन्दांसि केशवगणास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्ष मोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रचिप् च भगवन्नधोरोत्तरोष्टौ तारागणाश्च दशनाश्यमनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरो जिह्वाजलं वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवा भुजास्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्म इह देवमनः सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहावसनं तु सन्ध्ये शेषः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः सदयोर्नखास्ते हस्त्युष्टरसैन्धवमुखागमनं तु कालः विप्रादिवर्णभवनं वदनाब्जबाहुः चारूरुयुग्मचरणं करुणाम्बुधेते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोमा जीयादिदं वपुरनिर्वचनीयमीशा ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् नारायणम् अखिलगुरु भगवन्नमस्ते सर्वत्र नामसङ्कीर्तनं गोविन्दा गोविन्दा।